ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्मत्क्रमे तत्र 47 पाठः नैव 46 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् भाजपृथक्क्रमणि इति धातोः रूपाणि अस्माभिः पठितानि। तदनन्तरं सभाजप्रीतिदर्शनयोः प्रीतिसेवनयोः इति अन्ये कथयन्ति सभाजधातुं। ततः ऊनपरिहाणे इति धातोः रूपाणि पठितानि। ततः ऊनपरिहाणे इति धातोः लुङि कश्चन सैद्धान्तिकः विचारः अस्माभिः क्रियमाणः अस्ति। तत्र ऊन इ अत इति स्थिते णिचः लोपे सति चङि इति इत्यनेन द्वित्वादिकं कृत्वा न शब्दस्य आदौ द्वित्वं क्रियते। तदनन्तरम् उत्तरखण्डे विद्यमानस्य अकारस्य अतोलोपः इत्यनेन अलोपादिकं कृत्वा आडागमे वृद्धौ च सति औननत् इति रूपं भवति। तत्र इत्थं पूर्वपक्षः उपस्थापितः यत् प्रकृते द्वित्वात् प्राक् अतोलोपः प्रवर्तेत। तथा चेत् न इति शब्दे विद्यमानस्य अकारस्य लोपे सति न इति व्यञ्जनेन सह णिचः इकारस्य नि इति रूपस्य द्वित्वं स्यात्। तथा चेत् औनिनत् इति अनिष्टं रूपं स्यात्। तर्हि तत्र कथं वा अस्माभिः एषा अनिष्टता परिहर्तव्या, तदर्थं काचित् चर्चा क्रियमाणा वर्तते। तत्र समाधानं मूले उक्तम्। ओफ् युञ्जपरे इति पठिष्यमाणे सूत्रे पययोः नाम ओफ् पययोरपरे इति किमपि सूत्रं कर्तव्यम् इति कथयति इति वक्तव्ये। नाम तेनैव तत्र सिद्धं भवति। वर्गप्रत्याहारजकारग्रहः नाम पु इति पवर्गग्रहणं, यण् इति प्रत्याहारग्रहणं, पुनश्च जकारग्रहणं लिङ्गं भवति। कस्मिन् सिद्धान्ते णिचि अच आदेशः न स्यात् द्वित्वे कर्तव्ये इति। एवं खलु। तच्च आदौ नाम इदं लिङ्गम् आदौ ग्रन्थकारेण ओफ् युञ्जपरे इति सूत्रमादौ सम्यक् बोधितं, तस्य उदाहरणानि बोधितानि। तर्हि तत्र यदि वर्गप्रत्याहारजकाराणां ग्रहणं न भवति तर्हि अपि रूपाणि कथं सिद्ध्यन्ति इति प्रतिपादितम्। एतेषां वर्गप्रत्याहारजकाराणां ग्रहणं व्यर्थं सज्ञापयति यत् णिच्यजादेशः न स्यात् द्वित्वे कर्तव्ये इति तत्र विशेषः उक्तः। नाम णिचि अचः आदेशः यः कोऽपि तत्र अत उपधायाः इति वा उपधायाश्च इति ऋत इत्थं वा तन्न भवति इति। द्वित्वमेव आदौ भवति।
अतो लोपः इति परत्वं सदपि पूर्वं न प्रवर्तते, द्वित्वमेव आदौ भवति इति अस्माभिः सिद्धान्तः पठितः। यस्य च सिद्धान्तस्य अग्रे तत्र तत्र हेतुमण्णिच प्रकरणे अपि नितान्तं प्रयोजनम् अस्माभिः सम्मुखीकरिष्यते। सिद्धान्तानां नाम सिद्धान्तान्तराणाम् अवगमने अथवा तत्र तत्र एतादृश अजादेशद्वित्वयोः प्रसङ्गे सति। अतः सोऽयं विषयः जागरूकतया अस्माभिः अत्र बुद्धौ अवधारणीयः। तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तिषु प्रकृते एव नाम नित्यच आदेशो न स्यात् द्वित्वे कर्तव्ये इति योऽयं न्यायः अथवा योऽयं सिद्धान्तः अत्र उद्भूतः वर्तते, आविष्कृतः वर्तते, तत्र स्पष्टता यै इतोपि कश्चन विचारः, कश्चन पूर्वपक्षः उपस्थापितः, तस्य सिद्धान्तः च तस्य समाधानं च तत्र ईषदिव अस्माभिः आरब्धं ह्यः गतपाठे, परन्तु अद्य पुनः तत्र चर्चा कर्तव्या वर्तते। अतः नित्यच आदेशो न स्यात् इति विषयम् आदाय कस्तत्र पूर्वपक्षः अस्माभिः गते पाठे श्रुतः, तं पूर्वपक्षं श्रुत्वा पुनः मूलपङ्क्तिमादाय समन्वयनं वयं करिष्यामः। तत्र व्याख्यायां ननु कृतसंशब्दने अस्मादर्णौ उपधायाश्च इति ऋत इत्वेरपरत्वे किर्त इत्यस्मात् लुङि लोपे द्वित्वे हलादिशेषे कस्यच्युत्वे उत्तरखण्डे इकारस्य उपधायाञ्च इति दीर्घे अचिकीर्ततिति रूपमिष्यते। तन्न युज्यते द्वित्वे कर्तव्येणावच आदेशस्य निषिद्धतया इत्वात् प्रागेव कृत इत्यस्य द्वित्वे उरदत्वेरपरत्वे हलादिशेषे कस्यच्युत्वे उत्तरखण्डे ऋत इत्वेरपरत्वे उपधादीर्घे अचकीर्ततित्यापत्तेरित्यत आह इति आपत्तिः प्रकटिता। इतः अग्रे समाधानपङ्क्तिः सामान्येन गतपाठे पठिता, परन्तु तस्याः अर्थविवरणं, तस्याः समन्वयनम् अद्य अस्माभिः कर्तव्यं वर्तते इति एतावान् विशेषः, एतावान् भागः, व्याख्यायाः एतावत् पर्यन्तः भागः, किञ्च एतावत् सैद्धान्तिकविशेषः अस्माभिः गते पाठे पठितः। अयं 46 पाठः अस्मत्क्रमे तत्र गतपाठः प्रवृत्तः। मित्राणि, अधुना तावत् चुरादिप्रकरणस्य अस्य अस्मत्क्रमे 47 पाठः तत्र आरब्धो भवति। तत्र अग्रे व्याख्याता कथयति यत्र द्विरुक्ता विद्याति। तत्र मूले पङ्क्तिः समाधानपरा सकृत्सामान्येन गतपाठे पठिता, पुनः पठामः। यत्र अभ्यासोत्तरखण्डस्य आद्यः अच् प्रक्रियायां परिनिष्ठिते रूपे वा अवर्णः लभ्यते तत्रैवायं निषेधः। एवं खलु? नाम द्विरुक्ते सति अथवा द्विरुक्तत्वं यदा भवति अथवा द्वित्वं यत्र कृतं भवति, अभ्यासोत्तरखण्डस्य नाम अभ्यासात् परतः विद्यमानः यः खण्डः, नाम तस्य द्वित्वस्य परतः विद्यमानः भागः, आद्यः अच प्रक्रियायां परिनिष्ठिते रूपे, प्रक्रियायां सत्यां परिनिष्ठिते रूपे वा अवर्णः लभ्यते, नाम विकल्पेन अवर्णः लभ्यते, तत्रैव अयं निषेधः भवति इत्युच्यते। कुतः? ज्ञापकस्य सजातीयापेक्षत्वात्, नाम सजातीयेषु एव ज्ञापकं प्रवर्तते इति। तत् पश्यामः। व्याख्यातुः विवरणमपि पुरस्कृत्य सः कथम् अस्याः पङ्क्तेः समन्वयनं सरलतया कुर्वन्नस्ति इति कथयति। यत्र धातौ चङि दुर्वचने कृते
अभ्यासोत्तरखण्डस्य अस्माभिः तत्र चङि परतः द्वित्वं तत्र औननत् इत्यत्रापि कृतं, किञ्च प्रकृते अपि अचिकीर्तत् इत्यत्रापि दृष्टं कथयति। यत्र धातोः चङि द्वित्वे कृते अभ्यासोत्तरखण्डस्य आद्यः अच् अवर्णः लभ्यते तत्रैव द्वित्वे कार्ये णावचः आदेशः न इत्ययन्निषेधः इत्यन्वयः। सम्यक् कथयति। यद्यपि धातोः अवयवस्य एकाचः द्वित्वे कृते अभ्यासोत्तरखण्डे द्वितीयस्य अचः अभावात् आद्यः अच् इति व्यर्थमेव, एवं खलु। तदेव पुनः पश्यामः। यद्यपि धातोः अवयवस्य एकाचः द्वित्वे कृते अभ्यासोत्तरखण्डे द्वितीयस्य अचः अभावात् आद्यः अच् इति व्यर्थमेव, तथापि स्पष्टतार्थं तदित्याहुः, नाम स्पष्टतार्थं तदित्युच्यते। अग्रे कथयति। नन्वभ्यासोत्तरखण्डस्य आद्यः अजवर्णः नाम अच् अवर्णः इति स्यात् वा इति लभ्यते इत्यत्र किम् अवर्णः द्वित्वप्रवृत्तिवेलायां विवक्षितः उत परिनिष्ठिते रूपे विवक्षितः, एवं खलु। तत्र कथयति। नाद्यः क्षुधातोर्ण्यन्तात् सनि चुक्षावयिषति इत्यत्र क्षु इत्यस्य द्वित्वे कृते अभ्यासोत्तरखण्डे प्रक्रियादशायाम् अवर्णाभावेन, तत्र अवर्णः नास्ति खलु, वृद्ध्यावादेशयोर्निषेधः अप्रवृत्त्या द्वित्वात् प्रागेव परत्वात् वृद्ध्यावादेशयोः क्षाव इत्यस्य द्वित्वे चिक्षावयिषतीत्यापत्तेः, परन्तु रूपं किमपेक्षितं? चुक्षावयिषति इति रूपमपेक्षितं। समीचीनम् इति प्रथमस्य पक्षस्यापि अर्थात् अत्र विद्यमानस्य प्रथमस्य अवान्तरपक्षस्यापि निरासः कृतः। अग्रे कथयति। न द्वितीयः ऊन इ आत इति स्थिते सति न इत्यस्य द्वित्वे अभ्यासोत्तरखण्डे अल्लोपे सत्यवर्णाभावेन णौ अल्लोपस्य निषेधः प्रवृत्त्या द्वित्वात् प्रागेव परत्वात् लोपे सति नि इत्यस्य द्वित्वे औनिनद् इति आपत्तेः इत्यत आह प्रक्रियादशायां परिनिष्ठिते रूपे इति वेति कथयति। तत्र कथयति। न तु अमुकत्रैव इत्याग्रहः इति भावः। अमुके स्थाने एव एतद्भवतु इति एतादृशः आग्रहः अत्र नास्ति। कुतः? सजातीये पुयञ्जाम् अभ्यासोत्तरखण्डे अभ्यासपरत्वनियमादिति भावः, एवं खलु। सिद्धमिति कथयति। तेन अचिकीर्तत् इति सिद्धं तद् अत्र सर्वस्यापि विषयस्य इतोपि स्पष्टता भविष्यति। कथयति। प्रक्रियायां परिनिष्ठिते वा उत्तरखण्डे अवर्णाभावाद् ऋत इत्वस्य न निषेधः इति भावः। एवञ्च चुक्षावयिषति इत्यत्र क्षु इत्यस्य द्वित्वे प्रक्रियादशायाम् अभ्यासोत्तरखण्डे अवर्णाभावेऽपि परिनिष्ठिते रूपे तत्सत्त्वात् णौ गुणावादेशयोः भवत्येव द्वित्वे कार्ये निषेधः, नाम निषेधः भवत्येव इति। इदानीं पुनः तत्रैव आगच्छति। औननद् इत्यत्रापि णौ भवत्येव अल्लोपस्य निषेधः इत्याह प्रकृते द्विति। कथयति मूले। प्रकृते तु न शब्दस्य द्वित्वम् औननत् इत्यत्र खलु न शब्दस्य इति। कथयति। अल्लोपात् प्रागेव न शब्दस्य द्वित्वाश्रयणे प्रक्रियादशायाम् उत्तरखण्डे अवर्णलाभात् अल्लोपस्य निषेधे सति
न शब्दस्यैव द्वित्वं न तु निशब्दस्य इति भावः। खलु ततः उत्तरखण्डे अल्लोपः तर्हि न शब्दस्य द्वित्वानन्तरम् उत्तरखण्डे अल्लोपः इति भावः। अत्र न शब्दस्य द्वित्वार्थमेव ऊनधातोः अदन्तत्वं स्थितम् इति सैद्धान्तिकाः विचाराः अत्र चर्चिताः। यद्यपि एतत् सम्बद्धाः अन्ये विचाराः अस्माभिः नाम सन्नन्तप्रयोगस्य सिद्धिः तत्र द्वित्वादिव्यवस्था तत्सर्वम् अग्रे द्रक्ष्यते, तथापि प्रकृते मुख्यतया यः सिद्धान्तः अस्ति, कः सिद्धान्तः नाम णिच्च च आदेशः नैव भवति द्वित्वे कार्ये कर्तव्ये, सोऽयं सिद्धान्तः तत्र ओः पुयञ्जपरे इति ज्ञापकम् आदाय यः प्रतिपादितः तस्य अत्र सम्यक्तया बुद्धौ स्मरणं भवतु, यतोहि अग्रे गत्वा अस्मिन् विषये तत्र अपेक्षा भविष्यति। एवञ्च अत्रापि नाम अचिकीर्तत् इति आदाय अपि यः सिद्धान्तः आविष्कृतः तत्रापि अतीव सरलतया विषयः अयमेव बुद्धौ स्थापनीयः, यत्र उत्तरखण्डे आदिः अच् अवर्णः भवति तत्रैव अयं निषेधः प्रवर्तते। यत्र उत्तरखण्डे नाम द्वित्वानन्तरम् उत्तरखण्डे आदिः वर्णः इकारः ऋकारः अथवा उकारः इत्यादि लभ्यते, तत्र अस्य न्यायस्य प्रवृत्तिः न भवति इति सरलतया एषः अपि विषयः बुद्धौ स्थापनीयः, तावदेव। औननत् इत्यादिषु उत्तरखण्डे आदिः अच् अकारः अस्ति, नाम आदिः अच् इति उक्तं, सः तत्र अकारः एव अस्ति, यद्यपि ततः पूर्वं नकारः अस्ति, परन्तु अच् परिगणनायां सत्यां तु तत्र अकारः एव अस्ति। क्षि कृत् इत्यादीनां धातूनां सन्दर्भे सः च नास्ति, अतः अयं निषेधः तत्र तत्र न प्रवर्तते, केवलम् औननत् इत्यादि रूपेष्वेव प्रवर्तते इति भावः। समीचीनं। ततः अग्रे कथयति व्याख्याता फलान्तरं सूचयन्नाह, नाम अन्यत् फलं सूचयन् कथयति किं मा भवान् ऊननत् कथयति मूले मा भवान् ऊननत् इति माङः योगे अडागमः न भवति खलु, कथयति अग्लोपित्वान् नोपधाहरस्वेति भावः, नाम अग्लोपी वर्तते अयं धातुः, अतः प्रकृते ह्रस्वः न भवति इति। तत्र नाम धातुः एषः अग्लोपी वर्तते इति कारणात् प्रकृते उपधारस्वः न भवति इति, तावदेव। नाम एतादृशेषु प्रयोगेष्वपि उक्तस्य सिद्धान्तस्य प्रयोजनम् अस्ति, यत्र अडागमः आडागमः वा नास्ति इति भावः। इति कश्चन विशिष्टः सिद्धान्तः। णिच्च च आदेशो न भवति अथवा णिचि अचः आदेशः न स्यात् द्वित्वे कर्तव्ये इति असौ नियमः यः अत्र सिद्धान्तः यः पठितः तस्य अग्रे अग्रे तत्र तत्र अस्माभिः बुद्धौ अवस्थितिः कर्तव्या स्मर्तव्या। समीचीनम्। एवञ्च यद्यपि प्रकृते औननत् इत्येव अपेक्षितम्, औनिनत् इति न अपेक्षितम्, अतः अत्रैव आगत्य इदं स्मृतम् अस्माभिः। वस्तुतः अस्य सिद्धान्तस्य प्राप्तिः प्रवृत्तिस्तु णिचि परतः यत्र यत्र यदि णिचि परतः तत्र एवं चङि इत्यस्य प्रसङ्गे सति अचः आदेशात् पूर्वं सर्वत्रापि द्वित्वमेव कर्तव्यम्, अयञ्च प्रसङ्गः लुङि एव इत्यपि बुद्धौ स्थापनीयम्। अस्तु, अपि च अग्रे अस्माभिः हेतुमण्यन्तप्रकरणे ऊन इति धातुः अवश्यं स्मर्तव्यः।
नाम नाम तत्र हेतुमण्यन्तप्रकरणं पठन्तः वयम् आं णिच्च च आदेशो न स्याद्वित्वे कर्तव्ये इति सिद्धान्तः अस्माभिः क्व पठितः इति यदि क्वचित् अपेक्षा भविष्यति तर्हि ऊन इति धातुम् अवश्यं स्मरेम वयं। तस्मात् यदि कदाचित् अस्य सिद्धान्तस्य विस्मरणमपि स्यात् तर्हि वयं झटित्येव अत्र आगत्य एतं सिद्धान्तं स्मृत्वा अग्रे गन्तुं शक्नुमः। अपि च परिहाणार्थे अयम् ऊन इति धातुः भवति इत्यपि वयं तत्र बुद्धौ स्थापयेम। अस्तु, इदानीम् ऊनधातुव्याजेन कश्चन सिद्धान्तः महानेव सिद्धान्तः अस्माभिः ज्ञातः। इदानीं तत्र अग्रिमं धातुं पश्यामः। कोऽसौ अग्रिमः धातुः धातुपाठे इति चेत् ध्वनशब्दे इत्यस्ति। तस्य लुङि एकं रूपं मूले प्रदत्तं वर्तते, अदध्वनत्। तत्र अन्यानि सर्वाण्यपि रूपाणि वयमत्र वदिष्यामः। तत्र णिचि अलोपे च सति ध्वनि इति धातुः सिद्धः भवति। अस्य लटिपरस्मैपदपक्षे ध्वनयति ध्वनयतः ध्वनयन्ति ध्वनयसि ध्वनयथः ध्वनयथ ध्वनयामि ध्वनयावः ध्वनयामः। आत्मनेपदपक्षे ध्वनयते ध्वनयेते ध्वनयन्ते ध्वनयसे ध्वनयेथे ध्वनयध्वे ध्वनये ध्वनयावहे ध्वनयामहे। ततः लिटिपरस्मैपदपक्षे ध्वनयाञ्चकार ध्वनयाञ्चक्रतुः ध्वनयाञ्चक्रुः ध्वनयाञ्चकर्थ ध्वनयाञ्चक्रतुः ध्वनयाञ्चक्र ध्वनयाञ्चकार ध्वनयाञ्चकर ध्वनयाञ्चकृव ध्वनयाञ्चकृम। ततः भुविलिटि ध्वनयां बभूव ध्वनयां बभूवतुः ध्वनयां बभूवुः ध्वनयां बभूविथ ध्वनयां बभूवथुः ध्वनयां बभूव ध्वनयां बभूव ध्वनयां बभूविव ध्वनयां बभूविम। असिरिटि ध्वनयामास ध्वनयामासतुः ध्वनयामासुः ध्वनयामासिथ ध्वनयामासथुः ध्वनयामास ध्वनयामास ध्वनयामासिव ध्वनयामासिम। आत्मनेपदपक्षे ध्वनयाञ्चक्रे ध्वनयाञ्चक्राते ध्वनयाञ्चक्रिरे ध्वनयाञ्चकृषे ध्वनयाञ्चक्राथे ध्वनयाञ्चकृढ्वे ध्वनयाञ्चक्रे ध्वनयाञ्चकृवहे ध्वनयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे ध्वनयिता ध्वनयितारौ ध्वनयितारः ध्वनयितासि ध्वनयितास्थः ध्वनयितास्था ध्वनयितास्मि ध्वनयितास्वः ध्वनयितास्मः। आत्मनेपदपक्षे ध्वनयिता ध्वनयितारौ ध्वनयितारः ध्वनयितासे ध्वनयितासाथे ध्वनयिताध्वे ध्वनयिताहे ध्वनयितास्वहे ध्वनयितास्महे। ततः लृटि परस्मैपदपक्षे ध्वनयिष्यति ध्वनयिष्यतः ध्वनयिष्यन्ति ध्वनयिष्यसि ध्वनयिष्यथः ध्वनयिष्यथ ध्वनयिष्यामि ध्वनयिष्यावः ध्वनयिष्यामः। आत्मनेपदपक्षे ध्वनयिष्यते ध्वनयिष्येते ध्वनयिष्यन्ते ध्वनयिष्यसे ध्वनयिष्येथे ध्वनयिष्यध्वे ध्वनयिष्ये ध्वनयिष्यावहे ध्वनयिष्यामहे। ततः लोटिपरस्मैपदपक्षे ध्वनयतु ध्वनयतात् ध्वनयतां ध्वनयन्तु ध्वनयः ध्वनयतात् ध्वनयतं ध्वनयत ध्वनयानि ध्वनयाव ध्वनयाम। आत्मनेपदपक्षे ध्वनयतां ध्वनयेतां ध्वनयन्तां ध्वनयस्व ध्वनयेथां ध्वनयध्वं ध्वनयै ध्वनयावहै ध्वनयामहै। ततः लङि परस्मैपदपक्षे अध्वनयत् अध्वनयताम् अध्वनयन् अध्वनयः अध्वनयतम् अध्वनयत अध्वनयम् अध्वनयाव अध्वनयाम। आत्मनेपदपक्षे अध्वनयता अध्वनयेताम् अध्वनयन्त अध्वनयथाः अध्वनयेथाम् अध्वनयध्वम् अध्वनये अध्वनयावहि अध्वनयामहि। विधिलिङि परस्मैपदपक्षे ध्वनये ध्वनयेतां ध्वनयेयुः ध्वनयेः ध्वनयेतं ध्वनयेत ध्वनयेयं ध्वनयेव ध्वनयेम। आत्मनेपदपक्षे ध्वनयेत ध्वनयेयातां ध्वनयेरन् ध्वनयेथाः ध्वनयेयाथां ध्वनयेध्वं ध्वनयेय ध्वनयेवहि ध्वनयेमहि। ततः आशीलिङि परस्मैपदपक्षे
ध्वन्याध्वन्यास्तां ध्वन्यासुः ध्वन्याः ध्वन्यास्तं ध्वन्यास्ता ध्वन्यासं ध्वन्यास्वध्वन्यास्म आत्मनेपदपक्षे ध्वनयिषीष्टध्वनयिषीयास्तां ध्वनयिषीरन् ध्वनयिषीष्ठाः ध्वनयिषीयास्थां ध्वनयिषीढ्वं ध्वनयिषीय ध्वनयिषीवहि ध्वनयिषीमहि ततः लुङः मूले एकं रूपं दृष्टमेव अस्माभिः अदध्वनत् अदध्वनताम् अदध्वनन् अदध्वनः अदध्वनतम् अदध्वनत अदध्वनम् अदध्वनाव अदध्वनाम इति आत्मनेपदपक्षे नैव परस्मैपदपक्षे आत्मनेपदपक्षे अदध्वनता अदध्वनेताम् अदध्वनन्त अदध्वनथाः अदध्वनेथाम् अदध्वनध्वम् अदध्वने अदध्वनावहि अदध्वनामहि ततः लृङि परस्मैपदपक्षे अध्वनयिष्यत् अध्वनयिष्यताम् अध्वनयिष्यन् अध्वनयिष्यः अध्वनयिष्यतम् अध्वनयिष्यत अध्वनयिष्यम् अध्वनयिष्याव अध्वनयिष्याम आत्मनेपदपक्षे अध्वनयिष्यत अध्वनयिष्येताम् अध्वनयिष्यन्त अध्वनयिष्यथाः अध्वनयिष्येथाम् अध्वनयिष्यध्वम् अध्वनयिष्ये अध्वनयिष्यावहि अध्वनयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः वर्तते कूटपरितापे परितापार्थकः परिदाहे इत्यन्ये परिदाहार्थे अपि अयं वर्तते इति केचन कथयन्ति। तत्र अस्य रूपाणि वदामः। णिचि अलोपे च सति कूटि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे कूटयति कूटयतः कूटयन्ति कूटयसि कूटयथः कूटयथ कूटयामि कूटयावः कूटयामः आत्मनेपदपक्षे कूटयते कूटयेते कूटयन्ते कूटयसे कूटयेथे कूटयध्वे कूटये कूटयावहे कूटयामहे ततः लिटि परस्मैपदपक्षे कूटयाञ्चकार कूटयाञ्चक्रतुः कूटयाञ्चक्रुः कूटयाञ्चकर्थ कूटयाञ्चक्रतुः कूटयाञ्चक्र कूटयाञ्चकार कूटयाञ्चकर कूटयाञ्चकृप कूटयाञ्चकृप भुविलिटि कूटयां बभूव कूटयां बभूवतुः कूटयां बभूवुः कूटयां बभूविथ कूटयां बभूवथुः कूटयां बभूव कूटयां बभूव कूटयां बभूविव कूटयां बभूविम असिलिटि कूटयामास कूटयामासतुः कूटयामासुः कूटयामासिथ कूटयामासथुः कूटयामास कूटयामास कूटयामासिव कूटयामासिम आत्मनेपदपक्षे कूटयाञ्चक्रे कूटयाञ्चक्राते कूटयाञ्चक्रिरे कूटयाञ्चकृषे कूटयाञ्चक्राथे कूटयाञ्चकृढ्वे कूटयाञ्चक्रे कूटयाञ्चकृवहे कूटयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे कूटयिता कूटयितारौ कूटयितारः कूटयितासि कूटयितास्थः कूटयितास्थ कूटयितास्मि कूटयितास्वः कूटयितास्मः आत्मनेपदपक्षे कूटयिता कूटयितारौ कूटयितारः कूटयितासे कूटयितासाथे कूटयिताध्वे कूटयिताहे कूटयितास्वहे कूटयितास्महे लृटि परस्मैपदपक्षे कूटयिष्यति कूटयिष्यतः कूटयिष्यन्ति कूटयिष्यसि कूटयिष्यथः कूटयिष्यथ कूटयिष्यामि कूटयिष्यावः कूटयिष्यामः आत्मनेपदपक्षे कूटयिष्यते कूटयिष्येते कूटयिष्यन्ते कूटयिष्यसे कूटयिष्येथे कूटयिष्यध्वे कूटयिष्ये कूटयिष्यावहे कूटयिष्यामहे ततः लोटि परस्मैपदपक्षे कूटयतु कूटयतात् कूटयतां कूटयन्तु कूटय कूटयतात् कूटयतं कूटयत कूटयानि कूटयाव कूटयाम आत्मनेपदपक्षे कूटयतां कूटयेतां कूटयन्तां कूटयस्व कूटयेथां कूटयध्वं कूटयै कूटयावहै कूटयामहै ततः लङि परस्मैपदपक्षे अकूटयत् अकूटयताम् अकूटयन् अकूटयः अकूटयतम् अकूटयत अकूटयम् अकूटयाव अकूटयाम आत्मनेपदपक्षे अकूटयत अकूटयेताम् अकूटयन्त अकूटयथाः अकूटयेथाम् अकूटयध्वम्
अकूटये अकूटयावहि अकूटयामहि। ततः विधिनिः परस्मैपदपक्षे कूटयेत् कूटयेतां कूटयेयुः कूटयेः कूटयेतं कूटयेत कूटयेयं कूटयेव कूटयेम। आत्मनेपदपक्षे कूटयेत कूटयेयातां कूटयेरन् कूटयेथाः कूटयेयाथां कूटयेध्वं कूटयेय कूटयेवहि कूटयेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे कूट्यात् कूट्यास्तां कूट्यासुः कूट्याः कूट्यास्तं कूट्यास्ता कूट्यासं कूट्यास्व कूट्यास्म। आत्मनेपदपक्षे कूटयिषीष्ट कूटयिषीयास्तां कूटयिषीरन् कूटयिषीष्ठाः कूटयिषीयास्थां कूटयिषीध्वं कूटयिषीय कूटयिषीवहि कूटयिषीमहि। लुङि परस्मैपदपक्षे अजुकूटत् अजुकूटताम् अजुकूटन् अजुकूटः अजुकूटतम् अजुकूटत अजुकूटम् अजुकूटाव अजुकूटाम। आत्मनेपदपक्षे अजुकूटत अजुकूटेताम् अजुकूटन्त अजुकूटथाः अजुकूटेथाम् अजुकूटध्वम् अजुकूटे अजुकूटावहि अजुकूटामहि। ततः लृङि परस्मैपदपक्षे अकूटयिष्यत् अकूटयिष्यताम् अकूटयिष्यन् अकूटयिष्यः अकूटयिष्यतम् अकूटयिष्यत अकूटयिष्यम् अकूटयिष्याव अकूटयिष्याम। आत्मनेपदपक्षे अकूटयिष्यत अकूटयिष्येताम् अकूटयिष्यन्त अकूटयिष्यथाः अकूटयिष्येथाम् अकूटयिष्यध्वम् अकूटयिष्ये अकूटयिष्यावहि अकूटयिष्यामहि। ततः अग्रे तत्र अग्रिमः धातुः दृश्यते मूले संकेत ग्राम गुण गुण च आमन्त्रणे इति। संकेत ग्राम गुण गुण एते धातवः आमन्त्रणार्थे भवन्ति। चात् कूटोऽपि नाम चकारग्रहणं कृतं खलु अत्र चामन्त्रणे इति। अतः कूटधातुः अपि कूटधातुः आमन्त्रणार्थकोऽपि भवति। परिदाहार्थे परितापार्थे वा तु भवत्येव, परितापार्थे तु अस्ति एव। अस्तु, कूटयति इत्यादीनि रूपाणि अस्माभिः दृष्टान्येव। इदानीं तत्र संकेत इति धातोः रूपाणि वयं पठामः। णिचि अलोपे च सति संकेति इति धातुः सिद्धो भवति अस्य लटि परस्मैपदपक्षे। संकेतयति संकेतयतः संकेतयन्ति संकेतयसि संकेतयथः संकेतयथ संकेतयामि संकेतयावः संकेतयामः। आत्मनेपदपक्षे संकेतयते संकेतयेते संकेतयन्ते संकेतयस्ये संकेतयेथे संकेतयध्वे संकेतये संकेतयावहे संकेतयामहे। ततः लिटि परस्मैपदपक्षे संकेतयाञ्चकार संकेतयाञ्चक्रतुः संकेतयाञ्चक्रुः संकेतयाञ्चकर्थ संकेतयाञ्चक्रतुः संकेतयाञ्चक्र संकेतयाञ्चकार संकेतयाञ्चकर संकेतयाञ्चकृः संकेतयाञ्चकृम। भुवि लिटि संकेतयां बभूव संकेतयां बभूवतुः संकेतयां बभूवुः संकेतयां बभूविथ संकेतयां बभूवथुः संकेतयां बभूव संकेतयां बभूव संकेतयां बभूविव संकेतयां बभूविम। ततः असिलिटि संकेतयामास संकेतयामासतुः संकेतयामासुः संकेतयामासिथ संकेतयामासथुः संकेतयामास संकेतयामास संकेतयामासिव संकेतयामासिम। ततः आत्मनेपदपक्षे संकेतयाञ्चक्रे संकेतयाञ्चक्राते संकेतयाञ्चक्रिरे संकेतयाञ्चकृषे संकेतयाञ्चक्राथे संकेतयाञ्चकृड्वे संकेतयाञ्चक्रे संकेतयाञ्चकृवहे संकेतयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे संकेतयिता संकेतयितारौ संकेतयितारः संकेतयितासि संकेतयितास्थः संकेतयितास्थ संकेतयितास्मि संकेतयितास्वः संकेतयितास्मः। ततः आत्मनेपदपक्षे संकेतयिता संकेतयितारौ संकेतयितारः संकेतयितासे संकेतयितासाथे संकेतयिताद्वे संकेतयिताहे संकेतयितास्वहे संकेतयितास्महे। ततः लृटि परस्मैपदपक्षे संकेतयिष्यति संकेतयिष्यतः संकेतयिष्यन्ति
सङ्केतयिष्यसि सङ्केतयिष्यथः सङ्केतयिष्यथः सङ्केतयिष्यामि सङ्केतयिष्यावः सङ्केतयिष्यामः। आत्मनेपदपक्षे सङ्केतयिष्यते सङ्केतयिष्येते सङ्केतयिष्यन्ते सङ्केतयिष्यसे सङ्केतयिष्येथे सङ्केतयिष्यध्वे सङ्केतयिष्ये सङ्केतयिष्यावहे सङ्केतयिष्यामहे। ततः लोटि परस्मैपदपक्षे सङ्केतयतु सङ्केतयतात् सङ्केतयतां सङ्केतयन्तु सङ्केतय सङ्केतयतात् सङ्केतयत्तं सङ्केतयत सङ्केतयानि सङ्केतयाव सङ्केतयाम। आत्मनेपदपक्षे सङ्केतयतां सङ्केतयतां सङ्केतयेतां सङ्केतयन्तां सङ्केतयस्व सङ्केतयेथां सङ्केतयध्वं सङ्केतये सङ्केतयावहि सङ्केतयामहि। ततः लङि परस्मैपदपक्षे असङ्केतयत् असङ्केतयताम् असङ्केतयन् असङ्केतयतः असङ्केतयः असङ्केतयतम् असङ्केतयत असङ्केतयम् असङ्केतयाव असङ्केतयाम। आत्मनेपदपक्षे असङ्केतयत असङ्केतयेताम् असङ्केतयेरन् असङ्केतयथाः असङ्केतयेथाम् असङ्केतयध्वम् असङ्केतयेय असङ्केतयेवहि असङ्केतयेमहि। ततः विधिलिङ्गि परस्मैपदपक्षे सङ्केतयेत् सङ्केतयेतां सङ्केतयेयुः सङ्केतयेः सङ्केतयेतं सङ्केतयेत सङ्केतयेयं सङ्केतयेव सङ्केतयेम। आत्मनेपदपक्षे सङ्केतयेत सङ्केतयेयाथां सङ्केतयेरन् सङ्केतयेथाः सङ्केतयेयाथां सङ्केतयेध्वम् सङ्केतयेय सङ्केतयेवहि सङ्केतयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे सङ्केत्यात् सङ्केत्यास्तां सङ्केत्यासुः सङ्केत्याः सङ्केत्यास्तं सङ्केत्याः सङ्केत्यास्तं सङ्केत्यास्त सङ्केत्यासं सङ्केत्यास्व सङ्केत्यास्म। आत्मनेपदपक्षे सङ्केतयिषीष्ट सङ्केतयिषीयास्तां सङ्केतयिषीरन् सङ्केतयिषीष्ठाः सङ्केतयिषीयास्थां सङ्केतयिषीढ्वं सङ्केतयिषीय सङ्केतयिषीवहि सङ्केतयिषीमहि। ततः लुङि परस्मैपदपक्षे अससङ्केतत् अससङ्केतताम् अससङ्केतन् अससङ्केतः अससङ्केतताम् अससङ्केत अससङ्केतम् अससङ्केत अससङ्केतं पुनः वदामि परस्मैपदपक्षे अससङ्केतत् अससङ्केतताम् अससङ्केतन् अससङ्केतः अससङ्केततम् अससङ्केतत अससङ्केतम् अससङ्केताव अससङ्केताम। आत्मनेपदपक्षे अससङ्केत अससङ्केता अससङ्केताम् नैव अससङ्केत अससङ्केताम् अससङ्केतन्त एवमेव खलु। पुनः वदामि अससङ्केत अससङ्केताम् अससङ्केतन्त एवं वा अथवा एवम् नैव अससङ्केत अससङ्केतेताम् यतोहि धातुः सङ्केति इति अस्ति खलु अससङ्केतन्त एवम् मध्यमपुरुषे अससङ्केतथाः अससङ्केतेथाम् अससङ्केतध्वम् अससङ्केतेय अससङ्केतेवहि अससङ्केतेमहि। क्षन्तव्यः सत्यं एकवचने अससङ्केते अससङ्केते इति अससङ्केतेय इति न अससङ्केते अससङ्केतेवहि अससङ्केतेमहि एवं। ततः लृङि परस्मैपदपक्षे असङ्केतयिष्यत् असङ्केतयिष्यताम् असङ्केतयिष्यन् असङ्केतयिष्यः असङ्केतयिष्यतम् असङ्केतयिष्यत असङ्केतयिष्यम् असङ्केतयिष्याव असङ्केतयिष्याम। आत्मनेपदपक्षे असङ्केतयिष्यत असङ्केतयिष्येताम् असङ्केतयिष्यन्त असङ्केतयिष्यथाः असङ्केतयिष्येथाम् असङ्केतयिष्यध्वम् असङ्केतयिष्ये असङ्केतयिष्यावहे असङ्केतयिष्यामहे। ततः अग्रिमः धातुः वर्तते
ग्राम इति। तस्य मूले ग्रामयति इति रूपं दत्तमस्ति। वयम् अन्यानि सर्वाणि रूपाणि वदामः। तदेव णिचि अलोपे च सति ग्रामी इति धातुः सिद्धो भवति। तत्र लटि परस्मैपदपक्षे ग्रामयति ग्रामयतः ग्रामयन्ति ग्रामयसि ग्रामयथः ग्रामयथ ग्रामयामि ग्रामयावः ग्रामयामः। आत्मनेपदपक्षे ग्रामयते ग्रामयेते ग्रामयन्ते ग्रामयसे ग्रामयेथे ग्रामयध्वे ग्रामये ग्रामयावहे ग्रामयामहे। लिटि परस्मैपदपक्षे ग्रामयाञ्चकार ग्रामयाञ्चक्रतुः ग्रामयाञ्चक्रुः ग्रामयाञ्चकर्थ ग्रामयाञ्चक्रतुः ग्रामयाञ्चक्र ग्रामयान् चकार ग्रामयाञ्चकर ग्रामयाञ्चकृव ग्रामयाञ्चकृव। भुवि लिटि ग्रामयां बभूव ग्रामयां बभूवतुः ग्रामयां बभूवुः ग्रामयां बभूविथ ग्रामयां बभूवथुः ग्रामयां बभूव ग्रामयां बभूव ग्रामयां बभूविव ग्रामयां बभूविम। असि लिटि ग्रामयामास ग्रामयामासतुः ग्रामयामासुः ग्रामयामासिथ ग्रामयामासथुः ग्रामयामास ग्रामयामास ग्रामयामासिव ग्रामयामासिव। ततः लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे अपि वदामः। ग्रामयाञ्चक्रे ग्रामयाञ्चक्राते ग्रामयाञ्चक्रिरे ग्रामयाञ्चकृषे ग्रामयाञ्चक्राथे ग्रामयाञ्चकृड्वे ग्रामयाञ्चक्रे ग्रामयाञ्चकृवहे ग्रामयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे ग्रामयिता ग्रामयितारो ग्रामयितारः ग्रामयितासे ग्रामयितासाथे ग्रामयिताध्वे ग्रामयिताहे ग्रामयितास्वहे ग्रामयितास्महे। आत्मनेपदपक्षे ग्रामयिता ग्रामयितारो ग्रामयितारः ग्रामयितासे ग्रामयितासाथे ग्रामयिताध्वे ग्रामयिताहे ग्रामयितास्वहे ग्रामयितास्महे। लृटि परस्मैपदपक्षे ग्रामयिष्यति ग्रामयिष्यतः ग्रामयिष्यन्ति ग्रामयिष्यसि ग्रामयिष्यथः ग्रामयिष्यथ ग्रामयिष्यामि ग्रामयिष्यावः ग्रामयिष्यामः। आत्मनेपदपक्षे ग्रामयिष्यते ग्रामयिष्येते ग्रामयिष्यन्ते ग्रामयिष्यसे ग्रामयिष्येथे ग्रामयिष्यध्वे ग्रामयिष्ये ग्रामयिष्यावहे ग्रामयिष्यामहे। ततः लोटि परस्मैपदपक्षे ग्रामयतु ग्रामयतात् ग्रामयतां ग्रामयन्तु ग्रामय ग्रामयतात् ग्रामयतं ग्रामयत ग्रामयाणि ग्रामयाव ग्रामयाम। आत्मनेपदपक्षे ग्रामयतां ग्रामयेतां ग्रामयन्तां ग्रामयस्व ग्रामयेथां ग्रामयध्वं ग्रामयै ग्रामयावहै ग्रामयामहै। लङि परस्मैपदपक्षे अग्रामयत् अग्रामयताम् अग्रामयन् अग्रामयः अग्रामयतम् अग्रामयत अग्रामयम् अग्रामयाव अग्रामयाम। आत्मनेपदपक्षे अग्रामयता अग्रामयेताम् अग्रामयन्त अग्रामयथाः अग्रामयेथाम् अग्रामयध्वम् अग्रामये अग्रामयावहि अग्रामयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे ग्रामयेत् ग्रामयेतां ग्रामयेयुः ग्रामयेः ग्रामयेतं ग्रामयेत ग्रामयेयं ग्रामयेव ग्रामयेम। आत्मनेपदपक्षे ग्रामयेता ग्रामयेयातां ग्रामयेरन् ग्रामयेथाः ग्रामयेयाथां ग्रामयेध्वं ग्रामयेय ग्रामयेवहि ग्रामयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे ग्राम्यात् ग्राम्यास्तां ग्राम्यासुः ग्राम्याः ग्राम्यास्तं ग्राम्यास्त ग्राम्यासं ग्राम्यास्व ग्राम्यास्म। आत्मनेपदपक्षे ग्रामयीषीष्ट ग्रामयीषीयास्तां ग्रामयीषीरन् ग्रामयीषीष्ठाः ग्रामयीषीयास्तां ग्रामयीषीढ्वं ग्रामयीषीय ग्रामयीषीवहि ग्रामयीषीमहि। ततः लुङि परस्मैपदपक्षे अजग्रामत् अजग्रामताम् अजग्रामन् अजग्रामः अजग्रामतम् अजग्रामत अजग्रामम् अजग्रामाव अजग्रामाम। आत्मनेपदपक्षे अजग्रामत अजग्रामेताम् अजग्रामन्त अजग्रामथाः अजग्रामेथाम् अजग्रामध्वम् अजग्रामे अजग्रामावहि अजग्रामामहि। ततः लृङि परस्मैपदपक्षे अग्रामयिष्यत् अग्रामयिष्यताम् अग्रामयिष्यन्
अग्रामयिष्यः अग्रामयिष्यतम् अग्रामयिष्यत अग्रामयिष्यम् अग्रामयिष्याव अग्रामयिष्याम आत्मनेपदपक्षे अग्रामयिष्यत अग्रामयिष्येताम् अग्रामयिष्यन्त अग्रामयिष्यथाः अग्रामयिष्येथाम् अग्रामयिष्यध्वम् अग्रामयिष्ये अग्रामयिष्यावहि अग्रामयिष्यामहि। ततः अग्रे धातुः भवति कुण इति, तस्य कुणयति इति एकं रूपं मूले प्रदत्तं दृश्यते, रूपाणि वदामः। आम्, लटि परस्मैपदपक्षे तदेव णिचि अलोपे सति कुणि इति धातुः भवति। अतः लटि परस्मैपदपक्षे कुणयति कुणयतः कुणयन्ति कुणयसि कुणयथः कुणयथ कुणयामि कुणयावः कुणयामः आत्मनेपदपक्षे कुणयते कुणयेते कुणयन्ते कुणयसे कुणयेथे कुणयध्वे कुणये कुणयावहे कुणयामहे। ततः लिडि परस्मैपदपक्षे कुणयाञ्चकार कुणयाञ्चक्रतुः कुणयाञ्चक्रुः कुणयाञ्चकर्थ कुणयाञ्चक्रतुः कुणयाञ्चक्र कुणयाञ्चकार कुणयाञ्चक्र कुणयाञ्चकृव कुणयाञ्चकृम। भुविलिटि कुणयाम्बभुव कुणयाम्बभुवतुः कुणयाम्बभुवुः कुणयाम्बभूविथ कुणयाम्बभुवथुः कुणयाम्बभुव कुणयाम्बभूव कुणयाम्बभूविव कुणयाम्बभुविम। ततः असिलिटि कुणयामास कुणयामासतुः कुणयामासुः कुणयामासिथ कुणयामासतुः कुणयामास कुणयामास कुणयामासिव कुणयामासिम। ततः आत्मनेपदपक्षे कुणयाञ्चक्रे कुणयाञ्चक्राते कुणयाञ्चक्रिरे कुणयाञ्चकृषे कुणयाञ्चक्राथे कुणयाञ्चकृड्ढे कुणयाञ्चक्रे कुणयाञ्चकृवहे कुणयाञ्चकृमहे। लुटि परस्मैपदपक्षे कुणयिता कुणयितारौ कुणयितारः कुणयितासि कुणयितास्थः कुणयितास्थः कुणयितास्मि कुणयितास्वः कुणयितास्मः। आत्मनेपदपक्षे कुणयिता कुणयितारौ कुणयितारः कुणयितासे कुणयितासाथे कुणयिताध्वे कुणयिताहे कुणयितास्वहे कुणयितास्महे। लृटि परस्मैपदपक्षे कुणयिष्यति कुणयिष्यतः कुणयिष्यन्ति कुणयिष्यसि कुणयिष्यथः कुणयिष्यथः कुणयिष्यामि कुणयिष्यावः कुणयिष्यामः। आत्मनेपदपक्षे कुणयिष्यते कुणयिष्येते कुणयिष्यन्ते कुणयिष्यसे कुणयिष्येथे कुणयिष्यध्वे कुणयिष्ये कुणयिष्यावहे कुणयिष्यामहे। ततः लोटि परस्मैपदपक्षे कुणयतु कुणयतात् कुणयतां कुणयन्तु कुणय कुणयतात् कुणयतं कुणयत कुणयानि कुणयाव कुणयाम। आत्मनेपदपक्षे कुणयतां कुणयेतां कुणयन्तां कुणयस्व कुणयेथां कुणयध्वं कुणयै कुणयावहै कुणयामहै। ततः लङि परस्मैपदपक्षे अकुणयत् अकुणयताम् अकुणयन् अकुणयः अकुणयतम् अकुणयत अकुणयम् अकुणयाव अकुणयाम। आत्मनेपदपक्षे अकुणयत अकुणयेताम् अकुणयन्त अकुणयथाः अकुणयेथाम् अकुणयध्वम् अकुणये अकुणयावहि अकुणयामहे। ततः विधिलिङि परस्मैपदपक्षे कुणयेत् कुणयेतां कुणयेयुः कुणयेः कुणयेतं कुणयेत कुणयेयं कुणयेव कुणयेम। आत्मनेपदपक्षे कुणयेत कुणयेयातां कुणयेरन् कुणयेथाः कुणयेयाथां कुणयेध्वं कुणयेय कुणयेवहि कुणयेमहि। तथा आशीलिङि परस्मैपदपक्षे कुण्यात् कुण्यास्तां कुण्यासुः कुण्याः कुण्यास्तं कुण्यास्त कुण्यासं कुण्यास्व कुण्यास्म। आत्मनेपदपक्षे कुणयिषीष्ट कुणयिषीयास्तां कुणयिषीरन् कुणयिषीष्ठाः कुणयिषीयास्थां कुणयिषीध्वं कुणयिषीय कुणयिषीवहि कुणयिषीमहि। ततः लुङि परस्मैपदपक्षे अचुकुणत् अचुकुणताम् अचुकुणन् अचुकुणः अचुकुणतम् अचुकुणत अचुकुणम् अचुकुणाव अचुकुणाम। आत्मनेपदपक्षे अचुकुणत अचुकुणेताम् अचुकुणन्त अचुकुणथाः अचुकुणेथाम् अचुकुणध्वम् अचुकुणे अचुकुणावहि अचुकुणामहि। ततः लृङि परस्मैपदपक्षे अकुणयिष्यत् अकुणयिष्यताम् अकुणयिष्यन् अकुणयिष्यः अकुणयिष्यतम् अकुणयिष्यत अकुणयिष्यम् अकुणयिष्याव अकुणयिष्याम। आत्मनेपदपक्षे अकुणयिष्यत अकुणयिष्येताम् अकुणयिष्यन्त अकुणयिष्यथाः अकुणयिष्येथाम् अकुणयिष्यध्वम् अकुणयिष्ये अकुणयिष्यावहि अकुणयिष्यामहि।
अग्रे तत्र धातुः भवति गुण इति, तस्यापि एकं रूपं दत्तं वर्तते, गुणयति इति। तत्र णिचि अलोपे च सति गुणि इति धातुः भवति। तत्र गुणयति गुणयतः गुणयन्ति गुणयसि गुणयथः गुणयथ गुणयामि गुणयावः गुणयामः इति लठि परस्मैपदपक्षे रूपाणि भवन्ति। अपि च अल्लोपस्य स्थाने वद्भावात् उपधः गुणस्तु न, लघुपदगुणस्तु न अस्तु। ततः आत्मनेपदपक्षे गुणयते गुणयेते गुणयन्ते गुणयसे गुणयेथे गुणयध्वे गुणये गुणयावहे गुणयामहे। ततः लिटि परस्मैपदपक्षे गुणयाञ्चकार गुणयाञ्चक्रतुः गुणयाञ्चक्रुः गुणयाञ्चकर्थः गुणयाञ्चक्रतुः चक्र गुणयाञ्चकार गुणयाञ्चकर गुणयाञ्चकृव गुणयाञ्चक्रम। भुविलिटि गुणयां बभूव गुणयां बभूवतुः गुणयां बभूवुः गुणयां बभूविथ गुणयां बभूवथुः गुणयां बभूव गुणयां बभूव गुणयां बभूविव गुणयां बभूविम। ततः असिलिटि गुणयामास गुणयामासतुः गुणयामासुः गुणयामासिथ गुणयामासथुः गुणयामास गुणयामास गुणयामासिव गुणयामासिम। ततः लुटि परस्मैपदपक्षे गुणयिता गुणयितारो गुणयितारः नैव लिटि आत्मनेपदपक्षे गुणयाञ्चक्रे गुणयाञ्चक्राते गुणयाञ्चक्रिरे गुणयाञ्चकृषे गुणयाञ्चक्राथे गुणयाञ्चकृड्भे गुणयाञ्चक्रे गुणयाञ्चकृवहे गुणयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे गुणयिता गुणयितारो गुणयितारः गुणयितासि गुणयितास्थः गुणयितास्थ गुणयितास्मि गुणयितास्वः गुणयितास्मः। आत्मनेपदपक्षे गुणयिता गुणयितारौ गुणयितारः गुणयितासे गुणयितासाथे गुणयिताध्वे गुणयिताहे गुणयितास्वहे गुणयितास्महे। ततः लृटि परस्मैपदपक्षे गुणयिष्यति गुणयिष्यतः गुणयिष्यन्ति गुणयिष्यसि गुणयिष्यथः गुणयिष्यथ गुणयिष्यामि गुणयिष्यावः गुणयिष्यामः। आत्मनेपदपक्षे गुणयिष्यते गुणयिष्येते गुणयिष्यन्ते गुणयिष्यसे गुणयिष्येथे गुणयिष्यध्वे गुणयिष्ये गुणयिष्यावहे गुणयिष्यामहे। ततः लोटि परस्मैपदपक्षे गुणयतु गुणयतात् गुणयतां गुणयन्तु गुणय गुणयतात् गुणयतं गुणयता गुणयानि गुणयाव गुणयाम। आत्मनेपदपक्षे गुणयतां गुणयेतां गुणयन्तां गुणयस्व गुणयेथां गुणयध्वं गुणयै गुणयावहै गुणयामहै। ततः लङि परस्मैपदपक्षे अगुणयत् अगुणयताम् अगुणयन् अगुणयः अगुणयतम् अगुणयता अगुणयम् अगुणयाव अगुणयाम। आत्मनेपदपक्षे अगुणयता अगुणयेताम् अगुणयन्ता अगुणयथाः अगुणयेथाम् अगुणयध्वम् अगुणये अगुणयावहि अगुणयामहि। ततः विधिलिङि परस्मैपदपक्षे गुणयेत् गुणयेतां गुणयेयुः गुणयेः गुणयेतं गुणयेत गुणयेयं गुणयेव गुणयेम। आत्मनेपदपक्षे गुणयेता गुणयेयातां गुणयेरन् गुणयेथाः गुणयेयाथां गुणयेध्वं गुणयेया गुणयेवहि गुणयेमहि। ततः आशीलिङि परस्मैपदपक्षे गुण्यात् गुण्यास्तां गुण्यासुः गुण्याः गुण्यास्तं गुण्यास्त गुण्यासं गुण्यास्व गुण्यास्म। आत्मनेपदपक्षे गुणैषीष्ट गुणैषीयास्तां गुणैषीरन् गुणैषीष्ठाः गुणैषीयास्थां गुणैषीढ्वं गुणैषीय गुणैषीवहि गुणैषीमहि। ततः लुङि परस्मैपदपक्षे अजुगुणत् अजुगुणताम् अजुगुणन् अजुगुणः अजुगुणतम् अजुगुणता अजुगुणम् अजुगुणाव अजुगुणाम। आत्मनेपदपक्षे अजुगुणता अजुगुणेताम् अजुगुणन्ता अजुगुणथाः अजुगुणेथाम् अजुगुणध्वम् अजुगुणे अजुगुणावहि अजुगुणामहि। ततः लृङि परस्मैपदपक्षे अगुणयिष्यत् अगुणयिष्यताम् अगुणयिष्यन् अगुणयिष्यः अगुणयिष्यतम् अगुणयिष्यत अगुणयिष्यम् अगुणयिष्याव अगुणयिष्याम। आत्मनेपदपक्षे अगुणयिष्यता अगुणयिष्येताम् अगुणयिष्यन्त अगुणयिष्यथाः अगुणयिष्येथाम् अगुणयिष्यध्वम् अगुणयिष्ये अगुणयिष्यावहि अगुणयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति।
अग्रे मूले उच्यते पाठान्तरं। व्याख्याता कथयति पाठान्तरमिति केतश्रावणे इत्यादि ज्ञेयम् इत्यर्थः। केतश्रावणे निमन्त्रणे च केतयति निकेतयति। तत्र गुणगुणचामन्त्रणे चकारात् केतेति नाम कथयति समुच्चीयते इति शेषः। व्याख्याता कथयति चकारात् केतेति नाम केत इत्यपि अत्र समुच्चीयते इत्येतस्मिन् अर्थे। कस्मिन् अर्थे? आमन्त्रणार्थे इति भावः। एवं खलु। अतः एते तत्र भवन्ति विशेषाः। आं तर्हि पाठान्तरमादाय यः धातुः पठ्यमानः अस्ति केत, तदीयानि अपि रूपाणि अत्र सन्ति द्रष्टव्यानि। आम्, तत्र लटिपरस्मै नाम णिचि अलोपे सति केति इति धातुः सिद्धः भवति। तस्य लटिपरस्मैपदपक्षे केतयति केतयतः केतयन्ति, केतयसि केतयर्थः केतयथ, केतयामि केतयावः केतयामः। तत्र मूले केतयति इति एकं रूपं दत्तमस्ति, निकेतयति इति नि उपसर्गपूर्वकतया अपि एकं रूपं दत्तमस्ति। अस्तु, आम्, तर्हि तत्र आत्मनेपदपक्षे लटि केतयते केतयेते केतयन्ते केतयसे केतयेथे केतयध्वे केतये केतयावहे केतयामहे। ततः लिटि परस्मैपदपक्षे केतयांचकार केतयांचक्रतुः केतयांचक्रुः केतयांचकर्थ केतयांचक्रतुः केतयांचक्र केतयांचकार केतयांचक्रुव केतयांचक्रुम। आत्मनेपदपक्षे केतयांचक्रे केतयांचक्राते केतयांचक्रिरे केतयांचकृषे केतयांचक्राथे केतयांचकृढ्वे केतयांचक्रे केतयांचकृभे केतयांचकृमहे। भुवि लिटि केतयां बभूव केतयां बभूवतुः केतयां बभूवुः केतयां बभूविथ केतयां बभूवथुः केतयां बभूव केतयां बभूव केतयां बभूविव केतयां बभूविमन्। असिलिटि केतयामास केतयामासतुः केतयामास केतयामास केतयामासुः केतयामासिथ केतयामासथुः केतयामास केतयामास केतयामासिव केतयामासिम। लुटि परस्मैपदपक्षे केतयिता केतयितारौ केतयितारः केतयितासि केतयितास्थः केतयितास्थ केतयितास्मि केतयितास्वः केतयितास्मः। आत्मनेपदपक्षे केतयिता केतयितारौ केतयितारः केतयितासे केतयितासाथे केतयिताध्वे केतयिताहे केतयितास्वहे केतयितास्महे। लृटि परस्मैपदपक्षे केतयिष्यति केतयिष्यतः केतयिष्यन्ति केतयिष्यसि केतयिष्यथः केतयिष्यथ केतयिष्यामि केतयिष्यावः केतयिष्यामः। आत्मनेपदपक्षे केतयिष्यते केतयिष्येते केतयिष्यन्ते केतयिष्यसे केतयिष्येथे केतयिष्यध्वे केतयिष्ये केतयिष्यावहे केतयिष्यामहे। ततः लोटि परस्मैपदपक्षे केतयतु केतयतात् केतयतां केतयन्तु केतय केतयतात् केतयतं केतयत केतयानि केतयाव केतयाम। आत्मनेपदपक्षे केतयतां केतयेतां केतयन्तां केतयस्व केतयेथां केतयध्वं केतयै केतयावहै केतयामहै। लङि परस्मैपदपक्षे अकेतयत् अकेतयेत अकेतयत् अकेतयताम् अकेतयन् अकेतयः अकेतयतम् अकेतयत अकेतयम् अकेतयाव अकेतयाम। आत्मनेपदपक्षे अकेतयता अकेतयेताम् अकेतयन्त अकेतयथाः अकेतयेथाम् अकेतयध्वम् अकेतये अकेतयावहि अकेतयामहि। ततः विधिलिङि परस्मैपदपक्षे केतयेत् केतयेत् केतयेतां केतयेयुः केतयेः केतयेतं केतयेत केतयेयं केतयेव केतयेम। आत्मनेपदपक्षे केतयेत केतयेयातां केतयेरन् केतयेथाः केतयेयाथां केतयेध्वं केतयेय केतयेवहि केतयेमहि। आश्लिङि परस्मैपदपक्षे केत्यात् केत्यास्तां केत्यासुः केत्याः केत्यास्तं केत्यास्त केत्यासं केत्यास्व केत्यास्म। आत्मनेपदपक्षे केतयिषीष्ट केतयिषीयास्तां केतयिषीरन् केतयिषीष्ठाः केतयिषीयास्तां केतयिषीढ्वं केतयिषीय केतयिषीवहि केतयिषीमहि। लुङि परस्मैपदपक्षे अचिकेतत् अचिकेतताम् अचिकेतन् अचिकेतः अचिकेततम् अचिकेतत अचिकेतम् अचिकेताव अचिकेताम। आत्मनेपदपक्षे अचिकेतत अचिकेतेताम् अचिकेतन्त अचिकेतथाः अचिकेतेथाम् अचिकेतध्वम् अचिकेते अचिकेतावहि अचिकेतामहि। लृङि परस्मैपदपक्षे अकेतयिष्यत् अकेतयिष्यताम् अकेतयिष्यन् अकेतयिष्यः अकेतयिष्यतम् अकेतयिष्यत अकेतयिष्यम् अकेतयिष्याव अकेतयिष्याम। आत्मनेपदपक्षे
अकेतयिष्यत अकेतयिष्येताम् अकेतयिष्यन्त अकेतयिष्यथाः अकेतयिष्येथाम् अकेतयिष्यध्वम् अकेतयिष्ये अकेतयिष्यावहि अकेतयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। केत इति पाठान्तररूपेण पठितस्य धातोः अस्तु। अद्यतनपाठे तावत् एतावानेव विशेषः। अग्रिमं धातुम् आदाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते चुरादिप्रकरणस्यास्य अस्मत्क्रमे 47 एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।